इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः कृष्णप्रसादोपाध्यायः। आदौ मुख्यवार्ताः। संसदः सदनद्वयस्य कार्याचरणानि विपक्षिदलानां कोलाहलेन स्थगितानि। केन्द्रीय गृहमन्त्रालयेन कस्यचिदपि आततायि आक्रमणस्य साम्मुख्यार्थं जम्मूनगरे राष्ट्रिय सुरक्षा प्रहरी बलस्य एकं स्थायि केन्द्रं निर्मितमस्ति। अद्य सायंकालं यावत् दक्षिण पश्चिम बंगालखातेः उपरि विद्यमानः गहनः भारयुतः फेंगल चक्रवातः प्रभञ्जनरूपेण वर्धमानः अस्ति। अपि च भारतीयौ बैडमिंटन क्रीडकौ पीवी सिन्धु लक्ष्यसेनौ लखनऊ नगरे अस्य वर्षस्य सैयद मोदी अन्ताराष्ट्रिय BWF सुपर 30 इति क्रीडाचक्रे प्रथमस्तरीय क्रीडायां स्वं क्रीडास्पर्धां विजितवन्तौ। अथ वार्ताः विस्तरेण। संसदि एकं प्रमुखोद्योगि समूहं विरुध्य कथितोत्कोच प्रकरणेन सह नैकविषयान् आधृत्य कृतविरोधात्मक कोलाहलेन संसदः सदनयोः कार्यजातानि सम्पूर्णदिवसाय स्थगितानि। राज्यसभायां प्रथमस्थगनानन्तरं सदनस्य कार्याणि 11:30 समारब्धानि। परं कांग्रेसस्य, वामपन्थीदलानां, DMK दलस्य, तृणमूल कांग्रेसस्य, समाजवादी पार्टीति दलस्य, आम आदमी पार्टीति दलस्य अन्येषां च विपक्षिदलानां सदस्यैः कोलाहलात्मकः विरोधः आरब्धः। फलत्वेन सदनस्य समग्राण्यपि कार्यजातानि आदिवसं स्थगितानि। इतः पूर्वं राज्यसभाध्यक्षेण उपराष्ट्रपतिना श्री जगदीप धनखड़ेन च स्थगनादेशं निरस्तीकृत्य अभ्यर्थना कृतासीत् यत् सदस्याः विचारविनिमये उचितं वातावरणं निर्मापयेयुः इति। परं सदस्यैः तथा न कृतम्। अपरत्र लोकसभायां प्रथमस्थगनानन्तरं यदा 12:00 सदनस्य कार्यजातानि पुनरारब्धानि, परं राज्यसभावत् विपक्षिणां विरोधैः कार्यजातं पूर्णदिवसाय स्थगितम्। केन्द्रीय गृहमन्त्रालयेन कस्यचिदपि आततायि आक्रमणस्य साम्मुख्यार्थं जम्मूनगरे NSG इत्यस्य राष्ट्रिय सुरक्षा प्रहरी बलस्य एकं स्थायि केन्द्रं निर्मितमस्ति। अस्य बलस्य एकः विशिष्टांशः नगरे स्थायिरूपेण निवसति, येन स्थित्यानुरूपम् आततायिभिः समं निरसनात्मिका गतिविधिः निमिषेषु एव कर्तुं शक्ष्यते। विदेशसचिवः विक्रममिस्री इत्ययम् अद्य टोक्यो नगरे संरचनागत व्यापारं प्रौद्योगिकीं च समेत्य आर्थिक सुरक्षाम् अवलम्ब्य भारत जापान वार्तायाः प्रथमचरणस्य सहाध्यक्षतां जापानदेशीयेन उपविदेशमन्त्रिणा मासाटाका ओकानु इत्यमुना साकं कृतवान्। विहितवार्तायाम् उभयोः देशयोः हितधारकाः मन्त्रालयाः विभागाः अभिकरणानि च भागम् अभजन्। अस्याः वार्तायाः चर्चा अस्य वर्षस्य अगस्त मासस्य 20 दिनाङ्के नवदिल्ल्याम् आयोजिते भारत जापान 2+2 इत्यस्मिन् उपवेशनावधौ चर्चिता आसीत्। उभौ देशौ भारत जापान देशयोः व्यापार शैक्षणिक सहभागितायै नीति निपुणतायाः माध्यमेन आर्थिक हितानां संरक्षायै समंकितेषु क्षेत्रेषु सरलापूर्तिशृङ्खलायै आधारभूत संरचनायै च घनिष्ठ सहयोगस्य आवश्यकतां सबलं प्रतिपादितवन्तौ। अद्य सायंकालं यावत् दक्षिण पश्चिम बंगालखातेः उपरि विद्यमानः गहनभारयुतः फेंगल चक्रवातः प्रभञ्जनरूपेण वर्धमानः अस्ति। इदं चेन्नई नगरात् दक्षिण पूर्व दिशि प्रायः 90+500 किलोमीटर परिमाणे दूरे स्थितम् आसीत्। एषा स्थितिः उत्तर दक्षिण पूर्व दिशं प्रति निरन्तरं गच्छन्ती अग्रिम 12 होरासु तीव्रतां च प्राप्तुं शक्नोति। अग्रिमासु 48 होरासु तमिलनाडुतटं श्रीलङ्कातटं च प्रति निरन्तरं गच्छति। आकाशवाणी इत्यनेन सह वार्तालापं कुर्वन् IMD इत्यस्य वरिष्ठवैज्ञानिकः RK जेनामणिः अवदत् यत् आन्ध्रप्रदेशस्य तटीयक्षेत्रे अपि प्रचण्डतः अतिभारिवृष्टिः भवितुम् अर्हति। समीपस्थे श्रीलङ्कादेशे राष्ट्रिय भवन अनुसंधान संघटनेन कतिपयेषु मण्डलेषु अनेकेषु विभागीय सचिवालय क्षेत्राणां कृते
रक्तवार्णिकी सूचना प्रदत्तास्ति। द्वीपराष्ट्रस्य 17 मण्डलेषु 2 लक्षतः अधिकाः जनाः प्रभाविताः सन्ति इति विपद्व्यवस्थापन केन्द्रम् अवदत्। संस्कृतवार्तायाः संस्करणमिदम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव कार्यक्रमोऽयम् आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। राष्ट्रपतिः द्रौपदी मुर्मुः तमिलनाडुराज्यस्य 4 दिवसीय यात्रायाः प्रथमे सोपाने अद्य कोयम्बटूर सम्प्राप्तवती। राष्ट्रपतिः श्वः वेलिंग्टन इत्यत्र रक्षा सेवा समूह महाविद्यालयस्य एकस्मिन् कार्यक्रमे भागं भजिष्यति। अत्रावधौ संकाय सदस्यानां छात्रसंघस्य च अधिकारिणः सम्बोधयिष्यति। तदनु राष्ट्रपतिः द्रौपदी मुर्मुः शुक्रवासरे नीलगिर्यां जनजातीय समुदायैः सह वार्तामपि विधास्यति। इस्राएल हिजबुल्लाह इत्यनयोः मध्ये ऐतिहासिकः युद्धविरामः अद्य प्रभृतिः क्रियान्वितः जातः। अयं विरामः मासान् यावत् प्रचलितस्य भीषणसङ्घर्षात् अनन्तरं क्रियान्वितो अभवत्। एतस्मिन् सङ्घर्षे सहस्राधिकजनाः मृताः। अमेरिकादेशस्य महत्वपूर्णसहयोगेन सह कृता इयं सन्धिः महत्वपूर्णास्ति। अवधेयं वर्तते यत् एषा युद्धविरामसन्धिः 14 मासान् यावत् प्रचलिते युद्धे निर्णायकत्वेनापि अभिज्ञायते। प्रशासनेन अद्य नवदिल्ल्यां बालविवाह मुक्त भारतमिति राष्ट्रियाभियानस्य शुभारम्भो विहितः। अभियानस्यास्य उद्देश्यमस्ति भारतदेशः बालविवाह मुक्तं राष्ट्रं भवेदिति। महिला बाल विकास मन्त्रिणा अन्नपूर्णा देव्या अभियानस्यास्य शुभारम्भः कुर्वन्त्या प्रोक्तं यत् प्रशासनेन 30 जनपदानाम् अभिज्ञानं कृतमस्ति, यत्र अभिज्ञानमिदं प्रामुख्येन प्रचालयिष्यते। तयोक्तं यत् बालविवाहः न केवलम् एकः अपराधोऽस्ति, अपितु मानवाधिकाराणाम् उल्लङ्घनमपि अस्ति। अन्नपूर्णा देव्या निगदितं यत् बालविवाह मुक्त भारतमिति अभियानं केवलं 10-15 दिवसानाम् आयोजनं नास्ति, परमिदम् अभियानं निरन्तरतायुतः सत्प्रयासो वर्तते इति। आज हमने एक शपथ भी लिया है बाल विवाह मुक्त भारत के लिए। तो इस लक्ष्य को हासिल करना हम सब की जिम्मेवारी, जवाबदेही है। तो इसके लिए ये महज एक कार्यक्रम बन के न रह जाए, बल्कि इस कार्यक्रम को जन जन तक पहुंचाने का जिम्मा भी हम सब पर है। गुजरात राज्ये अद्य राज्य प्रशासनेन गांधीनगरे नूतना कुटीर ग्रामीण उद्योग नीतिः अनावृता, यस्य उद्देश्यम् आगामिषु 5 वर्षेषु अस्मिन् क्षेत्रे 12 लक्षाधिकं प्रत्यक्ष अप्रत्यक्ष वृत्ति अवसरान् कल्पयितुम् अस्ति इति। अधुना गोवायां समायोक्ष्यमाणे 55तमे भारतीय अन्ताराष्ट्रिय चलच्चित्र महोत्सवे सुविख्यातस्य चलच्चित्र निर्देशकस्य तपन सिन्हा इत्यस्य जीवनयात्राधारितः कार्यक्रमः समायोजितः। आयोजनस्य शीर्षकश्च आसीत् द स्पेक्ट्रम एंड द सोल। अर्जुन चक्रवर्ती, एन मनु चक्रवर्ती, शर्मिला टैगोर इत्येतैः सदस्यैः पूरितेन प्रतिष्ठित समूहेन तपन सिन्हावर्यस्य अतुलनीयायाः निर्देशककलायाः उपरि स्वमतं प्रकटितम्। आकाशवाण्या सह संवादे श्री अर्जुन चक्रवर्तिना प्रोक्तं यत् तपन सिन्हावर्येण 48 चलच्चित्राणां निर्देशनं कृतं, परं कस्मिन्नपि चलच्चित्रे विषयस्य शैल्याश्च पुनरावृत्तिः न कदापि कृतेति। इतः पूर्वं सुविदितस्य चलच्चित्रकारस्य आशुतोष गोवारिकरस्य अध्यक्षतायुतेन अन्ताराष्ट्रिय प्रतियोगितायाः निर्णायकमण्डलेन वर्षेऽस्मिन् प्रतियोगितावर्गे आगतानां चलच्चित्राणां विषये स्वमतं स्थापितम्। अस्मद्वार्ताहरेण सह भाषमाणः आशुतोषः अवोचत् यत् प्रतियोगिता श्रेण्यां 15 चलच्चित्राणि असाधारण गुणवत्तायुतानि आसन्। एषु भिन्नाः कथाः, भिन्नाश्च शैल्यः आसन् इति। भारतीयो बैडमिंटन क्रीडकौ पी.वी. सिन्धु लक्ष्यसेनौ लखनऊनगरे अस्य वर्षस्य सैयद मोदी अन्ताराष्ट्रिय BWF सुपर 30 इति क्रीडाचक्रे प्रथमस्तरीय क्रीडायां स्वं क्रीडास्पर्धां विजितवन्तौ इति वार्ताः।